श्रीपितृस्तोत्रम् जाबालिर्वाच वदमहाभागो वेदव्यास जगद्गुरो गुरूणां तारतम्यञ्च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरु श्रेयान् ज्येष्ठभ्राता पितामहा ससुरो मातुलश्चैव तथा मातामहः स्मृता। पितुर्ज्येष्ठ कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजना स्मृता। पत्न्यः पितामहादीनां तथैव गुरवः स्मृता। एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवता। पिता यस्य क्वचिद् दृष्टो न तस्य कस्यचिद् गतिः। जपोदानं तपो होमः स्नानं तीर्थक्रियाविधिः। अनुतापः पितुस्तीव्रं विषं दहति यं सुतं जपादिपि फलं तत्र दग्धक्षिप्तु जीववत्। पितर्थे पुण्यकर्माणि कुर्यात् सर्वाणि तत्सुतः। तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदते। यत्नातो पितरं यस्तु कियत्पुण्यं च कारयेत् स तत्पुण्यफलं कोटिगुणमाप्नोत्यसंशयम्। शृणु वक्ष्ये पितुस्तोत्रं विष्णवे ब्रह्मणोदितं। नाभिपोद्भवो येन तुष्टाव पितरं सताम्। ॐ नमः पितृजन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः। सदासुतोषाय शिवरूपाय ते नमः। सदा पराध्यक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः। संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः। तीर्थस्नानजपो होम जपादि यस्य दर्शनं महागुरोश्च गुरवे तस्मै पित्रे नमो नमः। यस्य प्रणामस्तवनात् कोटिश पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः। इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं। वदमहाभागो वेदव्यास जगद्गुरो गुरूणां तारतम्यञ्च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरु श्रेयान् ज्येष्ठभ्राता पितामहा ससुरो मातुलश्चैव तथा मातामहः स्मृता। पितुर्ज्येष्ठ कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजना स्मृता। पत्न्यः पितामहादीनां तथैव गुरवः स्मृता। एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवता। पिता यस्य क्वचिद् दृष्टो न तस्य कस्यचिद् गतिः। जपोदानं तपो होमः स्नानं तीर्थक्रियाविधिः। अनुतापः पितुस्तीव्रं विषं दहति यं सुतं जपादिपि फलं तत्र दग्धक्षिप्तु जीववत्। पितर्थे पुण्यकर्माणि कुर्यात् सर्वाणि तत्सुतः। तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदते। यत्नातो पितरं यस्तु कियत्पुण्यं च कारयेत् स तत्पुण्यफलं कोटिगुणमाप्नोत्यसंशयम्। शृणु वक्ष्ये पितुस्तोत्रं विष्णवे ब्रह्मणोदितं।
नाभिपोद्भवो येन तुष्टाव पितरं सताम्। ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय सर्गाय परिमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः। सदा सुतोषाय शिवरूपाय ते नमः। सदा पराध्यक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः। तीर्थस्नानतपो होम जपादि यस्य दर्शनं महागुरोस्य गुरवे तस्मै पित्रे नमो नमः। यस्य प्रणामस्तवनात् कोटिश पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः। इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं। वदमहाभागो वेदव्यास जगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरु श्रेयान् ज्येष्ठभ्राता पितामहा ससुरो मातुलश्चैव तथा मातामहः स्मृतः। पितुर्ज्येष्ठ कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजना स्मृता। पत्न्यः पितामहादीनां तथैव गुरवः स्मृता। एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः। पिता धर्मः पिता स्वर्गः पिता हि परमं तपः। पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवता। पिता यस्य क्वचिद् दृष्टो न तस्य कस्यचिद् गतिः। जपोदानं तपो होमः स्नानं तीर्थक्रियाविधिः। अनुतापः पितुस्तीव्रं विषं दहति यं सुतं जपादिपि फलं तत्र दग्धक्षिप्तुजीववत्। पितर्थे पुण्यकर्माणि कुर्यात् सर्वाणि तत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदते। यत्नातो पितरं यस्तु कियत्पुण्यं चकारयेत् स तत्पुण्यफलं कोटिगुणमाप्नोत्यसंशयम्। शृणु वक्ष्ये पितुस्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपोद्भवो येन तुष्टाव पितरं सताम्। ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय सर्गाय परिमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः। सदा सुतोषाय शिवरूपाय ते नमः। सदा पराध्यक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः। तीर्थस्नानतपो होम जपादि यस्य दर्शनं महागुरोस्य गुरवे तस्मै पित्रे नमो नमः। यस्य प्रणामस्तवनात् कोटिश पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः। इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं। वदमहाभागो वेदव्यास जगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते। व्यास उवाच माता पिता गुरु श्रेयान् ज्येष्ठभ्राता पितामहा ससुरो मातुलश्चैव तथा मातामहः स्मृतः।
पितुर्ज्येष्ठ कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वशा जनन्याश्च स्वशा गुरुजना स्मृता पत्न्यः पितामहादीनां तथैव गुरवः स्मृता एतेषु हि पिताश्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवता पिता यस्य क्वचिद् दृष्टो न तस्य कस्यचिद् गतिः जपोदानं तपो होमः स्नानं तीर्थक्रियाविधिः अनुतापः पितुस्तीव्रं विषं दहति यं सुतं जपादिपि फलं तत्र दग्धक्षिप्तु जीववत् पितर्थे पुण्यकर्माणि कुर्यात् सर्वाणि तत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदते यत्नातो पितरं यस्तु कियत्पुण्यं च कारयेत् स तत्पुण्यफलं कोटिगुणमाप्नोत्यसंशयम् शृणु वक्ष्ये पितुस्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपोद्भवो येन तुष्टाव पितरं सताम् ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय सर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदा सुतोषाय शिवरूपाय ते नमः सदा पराध्यक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानजपो होम जपादि यस्य दर्शनं महागुरोश्च गुरवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिश पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं वदमहाभागो वेदव्यास जगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते व्यास उवाच माता पिता गुरु श्रेयान् ज्येष्ठभ्राता पितामहा ससुरो मातुलश्चैव तथा मातामहः स्मृता पितुर्ज्येष्ठ कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वशा जनन्याश्च स्वशा गुरुजना स्मृता पत्न्यः पितामहादीनां तथैव गुरवः स्मृता एतेषु हि पिताश्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवता पिता यस्य क्वचिद् दृष्टो न तस्य कस्यचिद् गतिः जपोदानं तपो होमः स्नानं तीर्थक्रियाविधिः अनुतापः पितुस्तीव्रं विषं दहति यं सुतं जपादिपि फलं तत्र दग्धक्षिप्तु जीववत् पितर्थे पुण्यकर्माणि कुर्यात् सर्वाणि तत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदते यत्नातो पितरं यस्तु कियत्पुण्यं च कारयेत् स तत्पुण्यफलं कोटिगुणमाप्नोत्यसंशयम् शृणु वक्ष्ये पितुस्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपोद्भवो येन तुष्टाव पितरं सताम् ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय सर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च
नमः सदा सुतोषाय शिवरूपाय ते नमः सदा पराध्यक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानजपो होम जपादि यस्य दर्शनं महागुरोस्य गुरवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिश पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं वदमहाभागो वेदव्यास जगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते व्यास उवाच माता पिता गुरु श्रेयान् ज्येष्ठभ्राता पितामहा ससुरो मातुलश्चैव तथा मातामहः स्मृता पितुर्ज्येष्ठ कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजना स्मृता पत्न्यः पितामहादीनां तथैव गुरवः स्मृता एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवता पिता यस्य क्वचिद् दृष्टो न तस्य कस्यचिद् गतिः जपोदानं तपो होमः स्नानं तीर्थक्रियाविधिः अनुतापः पितुस्तीव्रं विषं दहति यं सुतं जपादिपि फलं तत्र दग्धक्षिप्तुजीववत् पितर्थे पुण्यकर्माणि कुर्यात् सर्वाणि तत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदते यत्नातो पितरं यस्तु कियत्पुण्यं चकारयेत् स तत्पुण्यफलं कोटिगुणमाप्नोत्यसंशयम् शृणु वक्ष्ये पितुस्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपोद्भवो येन तुष्टाौ पितरं सताम् ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदा सुतोषाय शिवरूपाय ते नमः सदा पराध्यक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानजपो होम जपादि यस्य दर्शनं महागुरोस्य गुरवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिश पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं वदमहाभागो वेदव्यास जगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते व्यास उवाच माता पिता गुरु श्रेयान् ज्येष्ठभ्राता पितामहा ससुरो मातुलश्चैव तथा मातामहः स्मृता पितुर्ज्येष्ठ कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजना स्मृता पत्न्यः पितामहादीनां तथैव गुरवः स्मृता एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवता
पिता यस्य क्वचिद् दृष्टो न तस्य कस्यचिद् गतिः जपोदानं तपो होमः स्नानं तीर्थक्रियाविधिः अनुतापः पितुस्तीव्रं विषं दहति यं सुतं जपादिपि फलं तत्र दग्धक्षिप्तु जीववत् पितर्थे पुण्यकर्माणि कुर्यात् सर्वाणि तत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदते यत्नातो पितरं यस्तु कियत्पुण्यं च कारयेत् स तत्पुण्यफलं कोटिगुणमाप्नोत्यसंशयम् शृणु वक्ष्ये पितुस्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपोद्भवो येन तुष्टाौ पितरं सताम् ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय सर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदासुतोषाय शिवरूपाय ते नमः सदा पराध्यक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानजपो होम जपादि यस्य दर्शनं महागुरोस्य गुरवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं वदमहाभागो वेदव्यास जगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते व्यास उवाच माता पिता गुरु श्रेयान् ज्येष्ठभ्राता पितामहा ससुरो मातुलश्चैव तथा मातामहः स्मृता पितुर्ज्येष्ठ कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजना स्मृता पत्न्यः पितामहादीनां तथैव गुरवः स्मृता एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवता पिता यस्य क्वचिद् दृष्टो न तस्य कस्यचिद् गतिः जपोदानं तपो होमः स्नानं तीर्थक्रियाविधिः अनुतापः पितुस्तीव्रं विषं दहति यं सुतं जपादिपि फलं तत्र दग्धक्षिप्तु जीववत् पितर्थे पुण्यकर्माणि कुर्यात् सर्वाणि तत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदते यत्नातो पितरं यस्तु कियत्पुण्यं च कारयेत् स तत्पुण्यफलं कोटिगुणमाप्नोत्यसंशयम् शृणु वक्ष्ये पितुस्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपोद्भवो येन तुष्टाौ पितरं सताम् ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय सर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदासुतोषाय शिवरूपाय ते नमः सदा पराध्यक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानजपो होम जपादि यस्य दर्शनं महागुरोस्य गुरवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः
इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं वदमहाभागो वेदव्यास जगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते व्यास उवाच माता पिता गुरु श्रेयान् ज्येष्ठभ्राता पितामहा ससुरो मातुलश्चैव तथा मातामहः स्मृता पितुर्ज्येष्ठ कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजना स्मृता पत्न्यः पितामहादीनां तथैव गुरवः स्मृता एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवता पिता यस्य क्वचिद् दृष्टो न तस्य कस्यचिद् गतिः जपोदानं तपो होमः स्नानं तीर्थक्रियाविधिः अनुतापः पितुस्तीव्रं विषं दहति यं सुतं जपादिपि फलं तत्र दग्धक्षिप्तुजीववत् पितर्थे पुण्यकर्माणि कुर्यात् सर्वाणि तत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदते यत्नातो पितरं यस्तु कियत्पुण्यं च कारयेत् स तत्पुण्यफलं कोटिगुणमाप्नोत्यसंशयम् शृणु वक्ष्ये पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपोद्भवो येन तुष्टाव पितरं सताम् ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदा सुतोषाय शिवरूपाय ते नमः सदा पराध्यक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानजपो होम जपादि यस्य दर्शनं महागुरोस्य गुरवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं वदमहाभागो वेदव्यास जगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते व्यास उवाच माता पिता गुरु श्रेयान् ज्येष्ठभ्राता पितामहा ससुरो मातुलश्चैव तथा मातामहः स्मृता पितुर्ज्येष्ठ कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजना स्मृता पत्न्यः पितामहादीनां तथैव गुरवः स्मृता एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवता पिता यस्य क्वचिद् दृष्टो न तस्य कस्यचिद् गतिः जपोदानं तपो होमः स्नानं तीर्थक्रियाविधिः अनुतापः पितुस्तीव्रं विषं दहति यं सुतं जपादिपि फलं तत्र दग्धक्षिप्तुजीववत् पितर्थे पुण्यकर्माणि कुर्यात् सर्वाणि तत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदते यत्नातो पितरं यस्तु कियत्पुण्यं च कारयेत् स तत्
पुण्यफलं कोटिगुणमाप्नोत्यसंशयम् शृणु वक्ष्ये पितुस्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपोद्भवो येन तुष्टाव पितरं सताम् ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय सर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदासुतोषाय शिवरूपाय ते नमः सदा पराध्यक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानतपोहोम जपादि यस्य दर्शनं महागुरोस्य गुरवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं वदमहाभागो वेदव्यासजगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते व्यास उवाच माता पिता गुरुश्रेयान् ज्येष्ठभ्राता पितामहा ससुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठ कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजना स्मृता पत्न्यः पितामहादीनां तथैव गुरवः स्मृता एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवता पिता यस्य क्वचित् दृष्टो न तस्य कस्यचित् गतिः जपोदानं तपोहोमः स्नानं तीर्थक्रियाविधिः अनुतापः पितुस्तीव्रं विषं दहति यं सुतं जपादिपि फलं तत्र दग्धक्षिप्तुजीववत् पितर्थे पुण्यकर्माणि कुर्यात् सर्वाणि तत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदते यत्नातो पितरं यस्तु कियत्पुण्यं च कारयेत् स तत्पुण्यफलं कोटिगुणमाप्नोत्यसंशयम् शृणु वक्ष्ये पितुस्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपोद्भवो येन तुष्टाव पितरं सताम् ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय सर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदासुतोषाय शिवरूपाय ते नमः सदा पराध्यक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानतपोहोम जपादि यस्य दर्शनं महागुरोस्य गुरवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं वदमहाभागो वेदव्यासजगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते व्यास उवाच
माता पिता गुरु श्रेयान् ज्येष्ठभ्राता पितामहा ससुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठ कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वशा जनन्याश्च स्वशा गुरुजना स्मृता पत्न्यः पितामहादीनां तथैव गुरवः स्मृता एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवता पिता यस्य क्वचित् दृष्टो न तस्य कस्यचित् गतिः जपोदानं तपो होमः स्नानं तीर्थक्रियाविधिः अनुतापः पितुस्तीव्रं विषं दहति यं सुतं जपादिपि फलं तत्र दग्धक्षिप्तुजीववत् पितर्थे पुण्यकर्माणि कुर्यात् सर्वाणि तत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदते यत्नातो पितरं यस्तु कियत्पुण्यं च कारयेत् स तत्पुण्यफलं कोटिगुणमाप्नोत्यसंशयम् शृणु वक्ष्ये पितुस्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपोद्भवो येन तुष्टाव पितरं सताम् ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदा सुतोषाय शिवरूपाय ते नमः सदा पराध्यक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानतपो होम जपादि यस्य दर्शनं महागुरोश्च गुरवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिश पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितम् तद्महाभागो वेदव्यास जगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते व्यास उवाच माता पिता गुरु श्रेयान् ज्येष्ठभ्राता पितामहा ससुरो मातुलश्चैव तथा मातामहः स्मृतः पितुर्ज्येष्ठ कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वशा जनन्याश्च स्वशा गुरुजना स्मृता पत्न्यः पितामहादीनां तथैव गुरवः स्मृता एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवता पिता यस्य क्वचित् दृष्टो न तस्य कस्यचित् गतिः जपोदानं तपो होमः स्नानं तीर्थक्रियाविधिः अनुतापः पितुस्तीव्रं विषं दहति यं सुतं जपादिपि फलं तत्र दग्धक्षिप्तुजीववत् पितर्थे पुण्यकर्माणि कुर्यात् सर्वाणि तत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदते यत्नातो पितरं यस्तु कियत्पुण्यं च कारयेत् स तत्पुण्यफलं कोटिगुणमाप्नोत्यसंशयम् शृणु वक्ष्ये पितुस्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपोद्भवो येन तुष्टाव पितरं सताम् ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय स्वर्गाय परमेष्ठिने
सर्वतीर्थावलोकाय करुणासागराय च नमः सदा सुतोषाय शिवरूपाय ते नमः सदा पराध्यक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानतपोहोम जपादि यस्य दर्शनं महागुरोश्च गुरवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं वदमहाभागो वेदव्यास जगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते व्यास उवाच माता पिता गुरु श्रेयान् ज्येष्ठभ्राता पितामहा ससुरो मातुलश्चैव तथा मातामहः स्मृता पितुर्ज्येष्ठ कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजना स्मृता पत्न्यः पितामहादीनां तथैव गुरवः स्मृता एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवता पिता यस्य क्वचित् दृष्टो न तस्य कस्यचित् गतिः जपोदानं तपोहोमः स्नानं तीर्थक्रियाविधिः अनुतापः पितुस्तीव्रं विषं दहति यं सुतं जपादिपि फलं तत्र दग्धक्षिप्तुजीववत् पितर्थे पुण्यकर्माणि कुर्यात् सर्वाणि तत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदते यत्नातो पितरं यस्तु कियत्पुण्यं च कारयेत् स तत्पुण्यफलं कोटिगुणमाप्नोत्यसंशयम् शृणु वक्ष्ये पितुः स्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपोद्भवो येन तुष्टाौ पितरं सताम् ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय सर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदा सुतोषाय शिवरूपाय ते नमः सदा पराध्यक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानतपोहोम जपादि यस्य दर्शनं महागुरोश्च गुरवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिशः पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितं वदमहाभागो वेदव्यास जगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते व्यास उवाच माता पिता गुरु श्रेयान् ज्येष्ठभ्राता पितामहा ससुरो मातुलश्चैव तथा मातामहः स्मृता पितुर्ज्येष्ठ कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजना स्मृता पत्न्यः पितामहादीनां तथैव गुरवः स्मृता एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः
पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवता पिता यस्य क्वचिद् दृष्टो न तस्य कस्यचिद् गतिः जपोदानं तपो होमः स्नानं तीर्थक्रियाविधिः अनुतापः पितुस्तीव्रं विषं दहति यं सुतं जपादिपि फलं तत्र दग्धक्षिप्तुजीववत् पितर्थे पुण्यकर्माणि कुर्यात् सर्वाणि तत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदते यत्नातो पितरं यस्तु कियत्पुण्यं च कारयेत् स तत्पुण्यफलं कोटिगुणमाप्नोत्यसंशयम् शृणु वक्ष्ये पितुस्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपोद्भवो येन तुष्टाव पितरं सताम् ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय सर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदा सुतोषाय शिवरूपाय ते नमः सदा पराध्यक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानजपो होम जपादि यस्य दर्शनं महागुरोस्य गुरवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिश पितृतर्पणम् अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितम् वदमहाभागो वेदव्यास जगद्गुरो गुरूणां तारतम्यं च कस्मात् किं फलमुच्यते व्यास उवाच माता पिता गुरु श्रेयान् ज्येष्ठभ्राता पितामहा ससुरो मातुलश्चैव तथा मातामहः स्मृता पितुर्ज्येष्ठ कनिष्ठश्च भ्राता ज्येष्ठा निजस्वसा पितुः स्वसा जनन्याश्च स्वसा गुरुजना स्मृता पत्न्यः पितामहादीनां तथैव गुरवः स्मृता एतेषु हि पिता श्रेयान् गुरुरेव महागुरुः पिता धर्मः पिता स्वर्गः पिता हि परमं तपः पितरि प्रीतिमापन्ने प्रीयन्ते सर्वदेवता पिता यस्य क्वचिद् दृष्टो न तस्य कस्यचिद् गतिः जपोदानं तपो होमः स्नानं तीर्थक्रियाविधिः अनुतापः पितुस्तीव्रं विषं दहति यं सुतं जपादिपि फलं तत्र दग्धक्षिप्तुजीववत् पितर्थे पुण्यकर्माणि कुर्यात् सर्वाणि तत्सुतः तेनाननुमतोऽप्येवं कुर्वन्नेवावसीदते यत्नातो पितरं यस्तु कियत्पुण्यं च कारयेत् स तत्पुण्यफलं कोटिगुणमाप्नोत्यसंशयम् शृणु वक्ष्ये पितुस्तोत्रं विष्णवे ब्रह्मणोदितं नाभिपोद्भवो येन तुष्टाव पितरं सताम् ॐ नमः पित्रे जन्मदात्रे सर्वदेवमयाय च सुखदाय प्रसन्नाय सुप्रीताय महात्मने सर्वयज्ञस्वरूपाय सर्गाय परमेष्ठिने सर्वतीर्थावलोकाय करुणासागराय च नमः सदा सुतोषाय शिवरूपाय ते नमः सदा पराध्यक्षमिणे सुखाय सुखदाय च दुर्लभं मानुषमिदं येन लब्धं मया वपुः संभावनीयं धर्मार्थे तस्मै पित्रे नमो नमः तीर्थस्नानजपो होम जपादि यस्य दर्शनं महागुरोस्य गुरवे तस्मै पित्रे नमो नमः यस्य प्रणामस्तवनात् कोटिश पितृतर्पणम्
अश्वमेधशतैस्तुल्यं तस्मै पित्रे नमो नमः। इदं स्तोत्रं पितुः पुण्यं यः पठेत् प्रयतो नरः प्रत्यहं प्रातरुत्थाय पितृश्राद्धदिनेऽपि च स्वजन्मदिवसे साक्षात् पितुरग्रे स्थितोऽपि वा न तस्य दुर्लभं किञ्चित् सर्वज्ञतादिवाञ्छितम्।